सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमस्सर्वेभ्यः पुनरेकवारं के आगतवन्तः। विद्यामहोदय अस्ति वा? अस्मि महोदय। शैलजा महोदय, पेम्मराजु अस्मि महोदय। अस्तु, उत्तमं। युबि महोदय, जेके महोदय अहं दृष्टवान्। गुरुमहोदय अपि अस्ति वा? नास्ति। नास्ति वा? स्मिता महोदय एब्सेंट। एब्सेण्ट् इति। अस्तु, तर्हि सरेम अग्रे। प्रश्नाः सन्ति वा केचन? महोदय, एकः प्रश्नः अस्ति। हा। विभक्तविषये एकः प्रश्नः अस्ति। चतुर्थी पंचमी षष्ठी सप्तमी एकवचने प्रत्यय अनुबन्धानां ञ अस्ति। यथा चतुर्थी ञे, पंचमी ञसि ञस्नि। ञ अनुबन्धस्य प्रयोजनं किम् अस्ति तत्र व्याकरणे? तत्र प्रक्रिया भवति भवति एव। अतः उदाहरणं दर्शयामि। बहुषु एकनिमिषं, तत्र कोष्टकं दर्शयामि प्रारम्भे, तेन सर्वैः प्रश्नस्य ज्ञानं भवेत्। एकनिमिषं, स्क्रीन् शेर्। दृश्यते वा स्क्रीन्? यस्, अस्तु। हा, तर्हि अत्र अत्र अस्ति खलु, गे गसि गस् गी इति। अत्र बहूनां शब्दानां केवलं एकवचन चतुर्थी पंचमी षष्ठी सप्तमी रूपेषु भिन्नं पदं भवति। यथा उदाहरणार्थं वदामि चेत् अत्र शब्दमञ्जरी अपि भवति खलु। शब्दमञ्जर्यां पतिः पत्युः पुल्लिङ्ग। अस्तु, अत्र पश्यन्तु, उदाहरणार्थमेव केवलम्। अत्र धेनु इति शब्दः। धेनुशब्दस्य रूपाणि यदि वयं द्रक्ष्यामः पश्यामः तर्हि यथा गुरुः, तस्य रूपाणि गुरुः, गुरु, गुरवः एतादृशानि रूपाणि भवन्ति। धेनुः इति स्त्रीलिङ्गशब्दः। अत्र पश्यन्तु, तस्य अन्यानि रूपाणि बहूनि रूपाणि गुरुवत् भवन्ति। बहूनि रूपाणि इत्युक्ते उदाहरणार्थं प्रथमा विभक्तौ, द्वितीया विभक्तौ, तृतीया विभक्तौ च। तथैव चतुर्थी पंचमी षष्ठी सप्तमी विभक्तिषु द्विवचने बहुवचने च रूपाणि गुरुवत् भवन्ति। केवलम् एकवचने चतुर्थी पंचमी षष्ठी सप्तमी तत्र विकल्पः अस्ति। तथैव अत्र पश्यन्तु, भू इत्यस्यापि अन्यत्र सर्वत्र समानप्रक्रिया, केवलं चतुर्थी पंचमी षष्ठी सप्तमी एकवचने, तत्र केवलम् अन्यत् किञ्चित् कार्यं वक्तव्यम् अस्ति। स्पष्टं वा? अत्र विकल्पः भवति। तथैव तर्हि एतत् सर्वं कथं वदामः? तर्हि पाणिनिः सर्वत्र लघुत्वं विवक्षते खलु। सूत्रेषु सर्वत्र लघुत्वं भवतु इति तस्य विवक्षा। तर्हि अत्र सर्वत्र ग स्थापयित्वा सः एकेन एव सूत्रेण अन्यत्र कुत्रचित् वदति, एतेषु स्थानेषु विकल्पः भवति इति। स्पष्टं? प्रयोजनं स्पष्टं वा? उदाहरणं गृहीत्वा किञ्चित् प्रक्रिया भवति। अष्टाध्याय्यां
हा एतत् वर्णम् एतेषु स्थानेषु चतुर्थी पंचमी षष्ठी सप्तमी एकवचने एतेषां सर्वेषां किञ्चित् कार्यं भिन्नं भवति। अस्तु। यदि तेन महर्षि पाणिनिना किं कृतम्, अत्र सर्वत्र ग इति अनुबन्धं स्थापयित्वा केवलं ग अत्र अस्ति चेत् किं भवेत् इति एकेन सूत्रेण एव सः वक्तुं शक्नोति इत्येव आशयः। ओके। स्पष्टं वा? एवं जस् इस् वेरि डिफरेंट फ्रॉम सत्यं। जस् शस् अत्रापि पश्यन्तु, जस् शस् अत्रापि जकारस्य अनुबन्धस्य इत् भूत्वा तस्य लोपः भवति, शकारस्य अपि लोपः भवति, लोपः। केवलं स एव अवशिष्यते। किन्तु सर्वत्र केवलं स इति नास्ति। उदाहरणार्थं स्त्रीलिङ्गपदं द्रक्ष्यामः, यथा धेनु एव द्रक्ष्यामः। धेनु न धेनु इति उत्तमं नास्ति उदाहरणं। नदीः, गावः, हलन्तशब्दानां प्रायः तत्र सुलभता भवति। एकनिमिषम्। वणिक् वणिक् भवतु, नो चेत् राजः, अत्र मरुत् भवतु। अत्र पश्यन्तु, प्रथमाविभक्तौ बहुवचने किं भवति? मरुतः। मरुतः। द्वितीयाविभक्तौ बहुवचने मरुतः। मरुतः। पंचमी षष्ठी एवं एकवचने मरुतः मरुतः। सत्यं। तत्रापि अत्र किं भवेत्? ससुजुषोः रुः खर्वसानयोर्विसर्जनीयः, स एव नियमः अत्रापि। यथा अत्र किमस्ति प्रत्ययः? जस् इति प्रत्ययः खलु। जस् प्रत्ययस्य केवलं सकार अवशिष्यते। सत्यं, तत्र अस् अवशिष्यते प्रायः। तर्हि सकारस्य एव महत्त्वम् इति चिन्तयतु। तस्य सकारस्य विसर्गः जायते प्रक्रियां भूत्वा, ससजुषोरुः खरवसानयोर्विसर्जनीयः इत्यनेन। तर्हि अत्र द्वयोः स्थानयोः जस् शस् तत्र सकारः अस्ति, तेन तस्य प्रभावेन अत्र द्वयोः स्थानयोः विसर्गः दृश्यते। अन्येषु स्थानेषु यथा रामः अस्ति चेत् रामः रामौ रामाः, किन्तु द्वितीयविभक्तौ रामं रामौ रामान् इति भवति। तर्हि भेदः जायते, कुत्रचित् भेदः जायते। तर्हि यत्र भेदः अस्ति तत्र एव भिन्नेन सूत्रेण किञ्चित् कार्यं वक्तव्यम् अस्ति। तस्मात् कारणात् सः अत्र जस् वदति, अत्र शस् वदति। ओके। तथैव अत्रापि गस् इति वदति, अत्र गसि अस्ति। अत्रापि पंचमी षष्ठी, अत्र गसि अत्र गस् इति। तत्रापि किञ्चित् भेदः अस्ति कुत्रचित् पंचमी स्थानेषु। तर्हि सुबन्तप्रकरणानां सुबन्तशब्दानां प्रक्रियां वयं न पठितवन्तः, किन्तु एतेन प्रायः कीदृशं कार्यं भवति इति वयम् ऊहां तु कर्तुं शक्नुमः। स्पष्टं वा? स्पष्टं महोदय। अस्तु, अन्यः प्रश्नः? तर्हि एतावत्पर्यन्तं वयं प्रारम्भे कारकमिति किम् इति अस्माभिः दृष्टमस्ति। तदनन्तरं विभक्तिविषयः, यथा अत्र उक्तमस्ति, पुनरेकवारम् अत्र दर्शयामि। आदौ कारकं निश्चेतव्यम्। अत्र सर्वे पश्यन्तु। एवं च द्वितीयोऽध्यायस्य अन्ते अत्र किम् उक्तमस्ति? आदौ कारकं निश्चेतव्यम्, ततः विभक्तिः विधेया इति एषः क्रमः कारकविभक्तौ इति ज्ञेयम्। अयं विषयः तु स्पष्टः खलु एतावत्पर्यन्तं? प्रथमं कारकं किति इति अस्माभिः निश्चेतव्यं, तदनन्तरं कारकम् अनुसृत्य का विभक्तिः भवति इत्यस्य विधानं भवति इति एकः विषयः। तर्हि विभक्तेः मुख्यनिमित्तं किमस्ति? कारकम् इति। किन्तु केवलं कारकम् इत्येव विभक्तेः निमित्तम् इति नास्ति। विभक्तेः अन्यानि अपि निमित्तानि सन्ति। कानि तानि निमित्तानि इत्युक्ते यथा अत्र सूचितमस्ति, प्रथमं तु कारकं विभक्तेः निमित्तं, द्वितीयं निमित्तं पदार्थयोगः इत्युक्ते अन्यत् किञ्चित् पदम् आगच्छति चेत् तस्य पदस्य प्रभावेन विभक्तिः अपि भवति। यथा उदाहरणार्थं
सीतया सह रामं वनं गच्छति, रामेण सह सीता वनं गच्छति, विना हरिं विना इति उपपदविभक्तयः इति वदामः। तत्र किं भवति? अन्येन पदार्थेन योगेन विभक्तिः भवति। तर्हि निमित्तं किं? पदार्थयोगः इति निमित्तं। स्पष्टं? द्वितीयं निमित्तं। तृतीयं निमित्तमस्ति प्रातिपदिकार्थः। कुत्रचित् न कारकं निमित्तं न वा पदार्थयोगः निमित्तं, किन्तु केवलं वाक्ये कस्यचित् प्रातिपदिकार्थस्य अर्थः भवतु इत्यस्मात् कारणात् अपि विभक्तिः भवति। तस्य उदाहरणानि अस्माभिः दृष्टानि। प्रथमा विभक्तेः मुख्यनिमित्तं तु प्रातिपदिकार्थः इत्येव अस्ति, न कारकम्। तदनन्तरं स्वस्वामी भावादिः सम्बन्धः इति एकः विशेषः अस्ति। यथा उदाहरणार्थं राज्ञः पुरुषः। कस्य पुरुषः? राजा अस्ति, राज्ञः पुरुषः। तर्हि राज्ञः पुरुषः इत्यत्र राज्ञः इति षष्ठी अभवत्। केन कारणेन? अत्र कारकं तु नास्ति, कस्यापि पदार्थस्य योगः अपि नास्ति, केवलं प्रातिपदिकार्थसूचनार्थम् इत्यपि नास्ति। तर्हि अत्र सम्बन्धः अस्ति। सः एकं निमित्तम्, अन्यत् निमित्तं। तथैव अन्तिमम् अस्ति कर्मप्रवचनीयः इति अन्यत् एकः विशेषः। उदाहरणार्थम् अत्र अस्माभिः दृष्टमस्ति। किमस्ति इत्युक्ते वृक्षं प्रति विद्योतते विद्युत्। विद्युत् कुत्र प्रकाशते? वृक्षं प्रति। तर्हि प्रति इति किञ्चित् पदं वयं वक्तुं शक्नुमः तस्य पदार्थस्य योगेन वृक्षम् इति। तर्हि पदार्थयोगः इत्येव किञ्चित् किमर्थं नास्ति इति प्रश्नः अत्र प्रष्टुं शक्नुमः। तर्हि अत्र एतेषाम् उपसर्गाणाम् अन्या एका विशेषसंज्ञा कृता अस्ति, कर्मप्रवचनीयः इति। तर्हि तस्मात् कारणात् अपि विभक्तयः भवन्ति इति अन्तिमं निमित्तं। तर्हि आहत्य विभक्तेः पञ्चनिमित्तानि। कारकम् इति मुख्यं, पदार्थयोगः। एतेषां ज्ञानं तु सुलभतया भवति एव। बहूनि उदाहरणानि अस्माभिः दृष्टानि। प्रातिपदिकार्थस्य विषये अपि वयं पठितवन्तः। स्वस्वामी भावादि सम्बन्ध इति सुलभः एव विषयः, राज्ञः पुरुषः। कर्मप्रवचने इति किञ्चित् भिन्नः विषयः, द्रक्ष्यामः अग्रे। तर्हि एतावत्पर्यन्तं विभक्तिनिमित्तानि स्पष्टानि वा? प्रश्नः? सरेम अग्रे तर्हि? अस्तु। तर्हि प्रथमा विभक्तिः इति तृतीयोऽध्यायः पठामः एकवारं। कः पठति अत्र? विद्यामहोदया एव पठतु। प्रथमा विभक्तिः। गौः गोष्ठमागच्छति। छात्रेण श्लोकः पठ्यते। प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा। नियतोपस्थितिकः प्रातिपदिकार्थः। मात्रशब्दस्य प्रत्येकं योगः। प्रातिपदिकार्थमात्रे लिङ्गमात्राध्यातिके संख्यामात्रे च प्रथमा स्यात्। प्रवृत्तिनिमित्तं व्यक्तिश्च प्रातिपदिकार्थः। यथा वृक्ष इति प्रातिपदिकस्य वृक्षत्वविशिष्टः वृक्षः इत्यर्थः। अत्र वृक्षत्वं प्रवृत्तिनिमित्तं, वृक्षः व्यक्तिः। एतादृशे प्रातिपदिकार्थे प्रथमा स्यात्। अत्र एकवारं किञ्चित् सूक्ष्मविषयः अस्ति। सूक्ष्मम् इत्युक्ते एतादृशं चिन्तनं प्रायः अस्माभिः न भवति। तस्मात् कारणात् एव सूक्ष्मः, न तु कश्चन किञ्चित्, न तु अन्यः कश्चित् क्लेशकरः अस्ति। अत्र किं भवति? यथा वयं वृक्षः इति वदामः, अयं वृक्षः, एषः वृक्षः। तर्हि वृक्षः इति उक्त्वा वयं किं सूचयितुम् इच्छामः इति चिन्तयन्तु। एषः वृक्षः इति वदामः, तर्हि नामकरणम् उत्तमम्। तर्हि अत्र किं भवति? चिन्तयन्तु, वृक्षत्वम् इति किञ्चित् अस्ति। वृक्षत्वं
इत्युक्ते वृक्षस्य भावः इति चिन्तयामः। तर्हि वृक्षत्वं कुत्र अस्ति? वृक्षे अस्ति। वृक्षे अस्ति। तर्हि एषः वृक्षः इति उक्त्वा अस्माभिः किं कृतमस्ति? वृक्षत्वस्य व्यक्तीकरणम् अत्र भवति इति वयं वदामः। व्यक्तीकरणम् इत्युक्ते रेण्डरिङ्ग् आफ् वृक्षत्वम् अयं वृक्षः। एतेन किं जातं? वृक्षत्वम् इति सामान्यभावः। वृक्षत्वं यदा वृक्षाः एतावत् चिन्तयन्तु यानि वृक्षाणि सन्ति सर्वाणि नष्टानि इति चिन्तयन्तु। तादृशं चिन्तनम् उत्तमं नास्ति, किन्तु चिन्तयन्तु सर्वाणि वृक्षाणि नष्टानि सन्ति, तर्हि तस्मिन् अवसरे वृक्षत्वम् इति अस्ति वा नास्ति? अस्ति एव खलु? वृक्षत्वम् अस्ति। तर्हि वृक्षत्वम् इति वृक्षात् भिन्नः। वृक्षः भिन्नः, वृक्षत्वं भिन्नः। अयं विषयः स्पष्टः? एतावत् चिन्तनं वयं कर्तुं शक्नुमः। वृक्षत्वम् इति किञ्चित् अस्ति यत् वृक्षात् वृक्षेभ्यः भिन्नः अयं विषयः। तर्हि वृक्षः इति वदामः चेत् तेन किम् अभवत्? वृक्षत्वस्य व्यक्तीकरणम् अभवत्। स्पष्टं वा? तावदेव। तर्हि अत्र वृक्षत्वं प्रवृत्तिनिमित्तं, वृक्षः व्यक्तिः, एतादृशे प्रातिपदिकार्थे प्रथमा स्यात्। तर्हि वृक्ष इति प्रातिपदिकं किं सूचयति? साक्षात् शब्दमञ्जर्यां यदि वृक्ष इत्यस्य रूपाणि वयं द्रक्ष्यामः, तत्र उपरितनभागे शब्दः वृक्ष इति दत्तमस्ति। प्रथमा विभक्तौ वृक्षौ वृक्षो वृक्षाः इति चिन्तयन्तु। तर्हि शब्दः वृक्ष इति उक्तमस्ति चेत् तस्य कः अर्थः? यथा अत्र दर्शयामि अत्र तर्हि अत्र उदाहरणार्थं गुरुः इति चिन्तयामः। गुरु इति दृश्यते वा अत्र? गुरु इति अत्र हेवि इति अस्ति, तद् अस्माकं तद् नास्ति ध्येयं। गुरुः अत्र पश्यन्तु, अत्र उकारान्तः पुल्लिङ्गः गुरुशब्दः इति उक्तमस्ति। अत्र गुरु इति शब्दः अस्ति, अत्र गुरुः इति प्रथमा विभक्ति एकवचनरूपम् अस्ति। अस्य गुरुशब्दस्य कः अर्थः? गुरुत्वम्। गुरुत्वं, केवलं गुरुत्वं। तस्य गुरुत्वस्य एकवचन व्यक्तीकरणं प्रथमा विभक्तौ गुरुः। तथा चिन्तयतु। तर्हि सः एव विषयः अत्र। वृक्षत्वं प्रवृत्तिनिमित्तं वृक्षः व्यक्तिः, एतादृशे प्रातिपदिकार्थे प्रथमा स्यात्। अयमेव सूक्ष्मविषयः। सर्वदा प्रातिपदिकं भावः सूचयति वा? इत्युक्ते अर्थः सूचयति। आम्, केवलं भाव इति न, तत्रापि बहु किञ्चित् अस्ति। जातिः सूचयति, गुणः सूचयति, व्यक्तिः सूचयति। गुण, जाति, व्यक्तिः, अनन्तरम् अन्यानि अपि कानिचन तत्र केचन अंशाः सन्ति। तत्सर्वं वदतु। One interpretation, it is not dhatu, it is not pratyay, the two main foundations of grammar. This is different from that. Satyam. That is also one way. That is प्रातिपदिकस्य व्याख्या तथापि भवति। सत्यम्। अत्र तेन किम् अभवत्? यत् भवान् उक्तवान्, यत् धातुः नास्ति, प्रत्ययः नास्ति, तत् प्रातिपदिकम् इति, समस्तम् अपि नास्ति, सत्यं, तत् प्रातिपदिकम् इति अर्थः। तर्हि प्रातिपदिकम् इति चिन्तयामः चेत् तस्य कः वा अर्थः इत्यस्य विषये अत्र चिन्तनं। धातुः नास्ति, प्रत्ययः नास्ति, समासः नास्ति, दीस् आर् आल् नेगेशन्स्। तदनन्तरं यत् अवशिष्टं तत् प्रातिपदिकं। तर्हि प्रातिपदिकस्य कः अर्थः इत्युक्ते व्यक्तीकरणम् इति एकः अर्थः। सो व्हाट इज नॉट प्रातिपदिकम् इज क्लेरिफाइड देयर। तर्हि अत्र एतावद् विषय, अयं विषयः स्पष्टः वा? वृक्षत्वं, वृक्षः व्यक्तिः। तर्हि अत्र किं भवति?
प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रम् नियत उपस्थितिकः प्रातिपदिकार्थ इत्युक्ते एतस्मिन् सूत्रे प्रातिपदिकार्थ इति सामान्य इति प्रथमं पदं तं गृहीत्वा अन्यानि पदानि योजयामः। मातृशब्दस्य प्रत्येकं योगः प्रातिपदिकार्थ मात्रे लिंगमात्रादि आधिक्ये संख्यामात्रे च प्रथमा स्यात् इत्युक्ते आहत्य अर्थः किं भवति? प्रातिपदिकस्य कश्चन अर्थः अस्ति, तदनन्तरं लिंगानुसारमपि कुत्रचित् परिवर्तनं भवति प्रातिपदिकस्यापि। यथा शत्रन्तपदानि सन्ति खलु, पठन् बालकः, पठन्ती बालिका, तावत् तत्र प्रातिपदिकमपि भिन्नं भवति। तर्हि कुत्रचित् लिंगानुगुणम् अपि प्रातिपदिकम् अस्ति, तदपि चिन्तनीयम्। अनन्तरं कुत्रचित् परिमाणस्य अपि विषयः अस्ति, यथा संख्यावाचकशब्दः अस्ति, तत्र प्रातिपदिकस्य अन्य किञ्चित् अर्थः नास्ति। यथा अहं वदामि एकः, अत्र एकशब्दस्य एकत्वम् एकः इति किञ्चित् न वक्तुं शक्नुमः। यथा वृक्षस्य विषये वदामः, एक इति शब्दः अस्ति चेत् तत्र एकः इति भवति। तत्र एकस्य एकत्वम् एकः इति भिन्न इति नास्ति। तर्हि तत्र केवलं परिमाणविषये एव प्रथमा भवति इति अत्र केचन सूक्ष्मविषयाः सन्ति। किन्तु आहत्य किं, यत्र प्रातिपदिकार्थः तस्य व्यक्तीकरणं भवेत् तत्र प्रथमा विभक्तिः, अत्र कारकं नास्ति। एतादृशम् उदाहरणम् अस्माभिः दृष्टमस्ति। गौः गोष्ठम् आगच्छति, अत्र किम् अभवत्? पठतु एकवारं, जिके महोदय पठतु। गौः गोष्ठम् आगच्छति। अत्र गो इति प्रातिपदिकस्य अर्थः गोत्वविशिष्टः गौः इति। अत्र गो शब्दात् प्रथमा। सूदः तण्डुलं पचति इति अस्माभिः दृष्टमस्ति खलु, तावदेव अत्रापि, न कश्चन भेदः। अत्र आगच्छति इति क्रियापदं ति प्रत्ययः साक्षात् कर्ता सूचयति। तस्मात् कारणात् गौः इत्यस्य पुनरेकवारं कारकत्वम् आवश्यकं नास्ति। केवलं गौः शब्दस्य व्यक्तीकरणार्थे अत्र गौ शब्दस्य प्रथमा विभक्तिरूपं गौः इति दत्तमस्ति। तथैव अन्यत् उदाहरणं पठतु भवानेव अग्रे। छात्रेण श्लोकः पठ्यते। अत्र श्लोक इति प्रातिपदिकस्य अर्थः श्लोकत्वविशिष्ट श्लोकः इति। अतः श्लोकशब्दात् प्रथमा। तावदेव। एतत् सूदेन तण्डुलं पच्यते, तण्डुलः पच्यते इति अस्माभिः दृष्टमस्ति। एतदपि उदाहरणं तावदेव। पठतु अग्रे। इदमत्र अवधेयं। गौः गोष्ठम् आगच्छति इत्यत्र गौः कर्ता, तथापि कर्तृ करणयोः तृतीया इति सूत्रेण तृतीया न प्रवर्तते। कुतः? कर्तरि अनभिहिते एव तृतीयायाः विधानात् न तु अभिहिते। यथा गावा गोष्ठं गम्यते इति। गौः गोष्ठम् आगच्छति इत्यत्र तु ति प्रत्ययेन आगच्छति। कर्तुः अभिहितत्वम् उक्तत्वात् न तृतीया, किन्तु प्रथमा प्रवर्तते। कुतः? कर्तुः अभिहितत्वेऽपि प्रातिपदिकार्थस्य सद्भावात् प्रथमायाः निमित्तं प्रातिपदिकार्थे ननु। एवं छात्रेण श्लोकः पठ्यते इत्यत्रापि। अत्र श्लोकः कर्म, तथापि कर्मणि द्वितीया इति सूत्रेण द्वितीया न प्रवर्तते। कुतः? कर्मणि अनभिहिते अनुक्ते एव द्वितीयायाः विधानात् न तु अभिहिते। यथा छात्रः श्लोकं पठति इति।
छात्रेण श्लोकः पठ्यते इत्यत्र तु ते इति प्रत्ययेन पठ्यते कर्मणः अभिहितत्वात् उक्तत्वात् न द्वितीया किन्तु प्रथमा प्रवर्तते। कुतः? कर्मणः अभिहितत्वेऽपि प्रातिपदिकार्थस्य संभावात् प्रातिपदिकार्थे हि प्रथमायाः प्रवृत्तौ निमित्तम् उच्चैर्गृहम् इत्यादौ अव्ययादपि अनेनैव सूत्रेण प्रथमा भवति। लिङ्गं परिमाणं वचनं चेति त्रीणि पदानि पुनः सन्ति, तानि नेह व्याख्यायन्ते। तर्हि अयमेव विषयः अत्र पुनरेकवारं विस्तारेण उक्तमस्ति। अत्र द्वयोः उदाहरणयोः प्रत्ययेन साक्षात् कारकम् उक्तमस्ति। गौः गोष्ठम् आगच्छति इत्यत्र ति प्रत्ययेन कर्ता उक्तमस्ति। तस्मात् कारणात् तस्य पुनरेकवारं कारकत्वम् आवश्यकं नास्ति, किन्तु तस्य प्रातिपदिकार्थं वक्तव्यमस्ति, तस्य व्यक्तीकरणम् आवश्यकम् अस्ति। तस्मात् कारणात् प्रथमा विभक्ति। सः एव विषयः अत्रापि। अन्तिमम् अग्रे शैलजा महोदय, शैलजा वी महोदय पठतु कृपया। सा किमपि उक्तं महोदय चाट् मध्ये ऐ एम् नाट् फीलिङ्ग् वेल् सो ऐ एम् क्विटिङ्ग् क्लास् नौ सारी। ओ तावद् वा? ओहो, अहं पठामि महोदय। पठतु पठतु महोदय। हे राम मां पाहि सम्बोधेन च इह प्रथमा स्यात् सम्बोधनम् अभिमुखीकृत्य ज्ञापनं प्रतिपदिकार्थेन सह सम्बोधनेऽधिके गम्यमाने अपि प्रथमा स्यादिति सूत्रस्य फलितोऽर्थः। हे राम मां पाहि। राम इति प्रातिपदिकम्। अत्र प्रातिपदिकार्थेन सह सम्बोधनार्थः अधिकतया गम्यते। तथापि रामशब्दात् प्रथमा स्यात् प्रकृतसूत्रेण। तर्हि फलितार्थ किम् इत्युक्ते अत्र सूत्रद्वयं, प्रथमा विभक्ति विधायक सूत्रद्वयं, प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति एकं, तस्मात् साक्षात् परमेव अन्यत् सूत्रमस्ति सम्बोधने च। तर्हि सम्बोधने अपि प्रथमा भवति इत्येव विषयः। सम्बोधनम् इत्युक्ते किम्? अभिमुखीकृत्य ज्ञापनम्। अभिमुखीकृत्य इत्युक्ते फेस् टु फेस्। फेस् टु फेस्। फेस् टु फेस्। अभिमुखम् इत्युक्ते साक्षात् फेस् टु फेस्। अभिमुखीकृत्य ज्ञापनम् इत्युक्ते किञ्चित् मया वक्तव्यमस्ति चेत् अहं ज्ञापयामि अभिमुखीकृत्य। So to convey face to face. Jnapanam is conveying abhimukhikrutya sakshat jnapanam. Pratipadikaarthena saha sambodhane adhike gamyamane api prathama syaditi sutrasya phalitah arthah. He Rama mam pahi. Rama iti pratipadikam. Atra pratipadikaarthena saha sambodhanarthah adhikataya gamyate. तथापि रामशब्दात् प्रथमा स्यात् प्रकृत सूत्रेण। तर्हि इत्यस्य विषये आवश्यकं चेत् पुनरेकवारम् आगच्छामः। द्वितीय अध्याये द्वितीयविभक्तिविधायकसूत्राणि सन्ति, तं पठित्वा अन्याः विभक्तयः सन्ति, तेषाम् एकवारं पठनं कृत्वा प्रथमाविभक्तिविषये किञ्चित् सूक्ष्मतया अस्माभिः प्रश्नाः सन्ति चेत् पुनरेकवारम् आगच्छामः, पठिष्यामः। अग्रे सरेम। तर्हि आहत्य प्रथमा विभक्तिः कुत्र भवति इत्युक्ते प्रातिपदिकार्थे सम्बोधने च इति द्वितीयम्। अस्तु, तर्हि द्वितीया विभक्तिः अयं बहु प्रायः बहुत्र इत्यस्य उपयोगं भवति। किमर्थं कारकं पठामः इति प्रश्नः भवति खलु अस्माकं।
तस्य उत्तरम् अत्र बहु विस्तारेण प्राप्यते, तस्मात् कारणात् एतस्य पठनं भवतु इति मम चिन्तनम्। एतत् पठामः। Long chapter. It's a very long chapter. अस्ति, किन्तु सत्यं दीर्घः अस्ति, किन्तु अत्र अयं किं करोति लेखकः इत्युक्ते यत्किमपि अस्ति तत् एकवारं सम्यक्तया उक्त्वा अपि अन्यत्र तस्य पुनरावृत्तिः भवति, तेषामेव अंशानां पुनरावृत्तिः भवति, तेन दृढता भवति। एषा शैली अस्य लेखकस्य। युवि महोदय पठतु कृपया। द्वितीया विभक्तिः चतुर्थभागः। कारक द्वितीया, उपपद द्वितीया चेति द्वितीया द्विविधा। कर्मसंज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कारका द्वितीया। परिगणत पदानां योगमात्रेण प्रवर्तमाना द्वितीया उपपद द्वितीया। कर्म प्रवचनीय संज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कर्म वचनीय द्वितीया। एषा उपपद द्वितीयायाम् एव अन्तर्भवति। कर्मणि द्वितीया। एकनिमिषम् अत्र किम् अभवत्, यत् अहं दर्शयन् अस्मि तत्र किञ्चित् भेदः अस्ति। भवतां हस्ते यत् पुस्तकमस्ति तत्र किञ्चित् भिन्नमस्ति। न जाने भवन्तः सर्वे कुत्र पश्यन्ति इति। साक्षात् पुस्तके पश्यन्ति सर्वे वा अत्र मम स्क्रीन् मध्ये यत् अस्ति तत् पश्यन्ति सर्वे? अहं पुस्तके पठामि। अस्तु, उत्तमम् उत्तमं। तत् पुस्तकस्य आवृत्तिः आधुनिका अस्ति, तस्मात् कारणात् तत्र यद् दत्तम् अस्ति तदेव समीचीनमिति वयम् अनुगृह्णामः। तर्हि अत्र किमस्ति, कारकद्वितीया, उपपदद्वितीया, कर्मप्रवचनीयद्वितीया इति द्वितीया त्रिविधा इति उक्तमस्ति अत्र। दिस् इस् ओल्डर् एडिशन्, I think what I'm sharing. कर्मसंज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कारकद्वितीया, एतत् तु सर्वत्र भवति। कर्मसंज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कारकद्वितीया इत्यस्य विषये प्रायः कश्चन प्रश्नः भवति वा? प्रायः न भवेत् खलु। यत्र कर्मसंज्ञा भवति, कर्मसंज्ञां पुरस्कृत्य द्वितीया भवति, कर्मणि द्वितीया, कारकद्वितीया, सः मुख्यविषयः। अनन्तरं परिगणितपदानां योगमात्रेण प्रवर्तमाना द्वितीया उपपदद्वितीया। यथा उदाहरणार्थं ग्रामम् अभितः वृक्षाः सन्ति। तत्र किम् अभवत्, ग्रामः इत्यस्य अभितः उभयतः इत्येतेषां योगेन ग्रामशब्दस्य द्वितीया अभवत् खलु, तत् उपपदद्वितीया। तथैव कर्मप्रवचनीय संज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कर्मप्रवचनीय द्वितीया इति पूर्वम् उक्तमासीत्। तदनन्तरम् अयमेव लेखकः स्पष्टीकरोति, एतद् भिन्नः प्रकारः नास्ति अयं, किन्तु कर्मप्रवचनीय द्वितीया अपि उपपदद्वितीयायाः एव प्रकारः, उपप्रकारः इत्येव विषयः। यथा अहमपि उक्तवान् खलु अत्र इत्यस्मिन् सन्दर्भे पदार्थयोगः उपपदद्वितीयविभक्तयः, तदनन्तरं कर्मप्रवचनीय। यथा वृक्षं प्रति विद्युत् प्रकाशते, तर्हि प्रति इत्यस्य योगेन वृक्षस्य वृक्षं जातं। तदपि वृक्षम् अभितः, ग्रामं वृक्षम् अभितः पक्षिणः सन्ति इति चिन्तयन्तु। सस्यानि सन्ति, वृक्षम् अभितः सस्यानि सन्ति। तत्रापि अभितः इत्यस्य योगेन वृक्षस्य द्वितीया विभक्तिः जाता। वृक्षं प्रति प्रकाशते विद्योतते विद्युत्, तत्र प्रति इत्यस्य योगेन वृक्षशब्दस्य द्वितीया विभक्तिः जाता। तर्हि तत्र समानता दृश्यते खलु। तर्हि अभितः उभयतः इति स्तः चेत् पदार्थयोगः वदामः।
प्रति अस्ति चेत् कर्मप्रवचनीय वदामः इति आवश्यकं नास्ति। कर्मप्रवचनीय अपि विभक्तेः एव उपप्रकारः इति वक्तुं शक्नुमः। स एव विषयः अत्र। स्पष्टं वा? आं महोदय। हा, तर्हि अग्रे पठतु युबि महोदय। कर्मणि द्वितीया 2.3.2 अनुक्ते कर्मणि द्वितीया स्यात्। एकनिमिषम्, अत्र एकः विषयः वदामि अहम्। अनुक्ते कर्मणि द्वितीया स्यात्। अनुक्ते इत्युक्ते किम्? न उक्तवान्। अनुक्ते अनभिहिते इति अस्ति। इत्येतेषां सूत्राणाम् अधिकारसूत्रमस्ति एकम् अनभिहिते इति। 232 इति कर्मणि द्वितीया अस्ति, किन्तु तस्मात् पूर्वम् एकं सूत्रमस्ति अनभिहिते इति। संख्याम् अहं न स्मरामि, किन्तु अष्टाध्याय्याम् इति पश्यन्ति चेत् 232 इत्यस्मात् पूर्वमेव अनभिहिते इत्युक्ते अनुक्ते इति अधिकारसूत्रमस्ति। सर्वत्र तस्य प्रभावः खलु अधिकारसूत्रस्य। यद्यपि अत्र केवलं कर्मणि द्वितीया इति सूत्रे उक्तमस्ति, केवलं पदद्वयमेव, अनभिहिते इत्युक्ते अनुक्ते इत्यस्यपि अधिकारसूत्ररूपेण अत्र प्रभावः अस्ति। अर्थः किं भवति? अनभिहिते इत्युक्ते अनुक्ते कर्मणि द्वितीया स्यात्। अनुक्ते इत्यस्य कः अर्थः इत्युक्ते यदि कर्म उक्तमेव अस्ति प्रत्ययेन तर्हि द्वितीया आवश्यकं नास्ति। यदि प्रत्ययेन कर्म उक्तं नास्ति तस्मिन् अवसरे कर्मणि द्वितीया। उदाहरणार्थं पाचकः तण्डुलं पचति, अत्र ति प्रत्ययः कर्म वदति वा? न वदति खलु। ति प्रत्ययः केवलं कर्ता वदति। स एव विषयः खलु। पाचकः तण्डुलं पचति अथवा तण्डुलान् पचति, तत्र केवलं वचनभेदः, किन्तु ति प्रत्ययेन कर्म उक्तं नास्ति, तस्मिन् अवसरे एव कर्मणि द्वितीया। अयमेव विषयः। तर्हि स्पष्टम्, अनुक्ते सति एव कर्मणि द्वितीया स्यात्। उक्तमस्ति चेत् नास्ति, अस्य सूत्रस्य प्रभावः नास्ति। स्पष्टं वा? उक्तमस्ति चेत् इत्युक्ते उदाहरणं किम्? पाचकेन तण्डुलः पच्यते। उत्तमं। तत्र ते प्रत्ययेन कर्म उक्तमस्ति, तस्मात् कारणात् कर्मणि द्वितीया कार्यं न करोति। तथापि तण्डुलस्य व्यक्तीकरणं तु आवश्यकमेव अस्ति, रेण्डरिङ्ग् आवश्यकमस्ति तण्डुल इत्यस्य वाक्ये। तर्हि किं कुर्मः? प्रातिपदिकार्थवचनलिङ्गमात्रे परिमाणमात्रे प्रथमा इत्यनेन प्रथमा भवति। सः एव विषयः। अग्रे पठतु महोदय। अनुक्ते कर्मणि द्वितीया स्यात्। द्वितीया विभक्ति विधायकं सूत्रमिदं कर्मणि द्वितीया भवति इति अनेन सूत्रेण उच्यते। किं तर्हि कर्म इत्याकाङ्क्षायाम् अष्टभिः सूत्रैः कैश्चित् वार्तिकैश्च कर्मसंज्ञा अभिधीयते। एतैः सूत्रैः इदं कर्मेति निर्णये जाते प्रकृतसूत्रेण एव द्वितीया प्रवर्तनीया। अतः कर्मसंज्ञा विधायकानि सूत्राणि बहूनि। कर्मसंज्ञाम् अवलम्ब्य द्वितीया विधायकं तु एकमेव सूत्रम्। उपपदद्वितीया विधायकानि सूत्राणि वार्तिकानि च अन्यानि सन्ति। अतः येन येन सूत्रेण कर्मसंज्ञा विधीयते तत्र तत्र कर्मणि द्वितीयेति एकेनैव सूत्रेण द्वितीया प्रवर्तते इति ज्ञेयम्। सर्वासु कारकविभक्तिषु एषैव सरणिः आहृता पाणिनिना इति स्मरणीयम्। तर्हि विषयः सुलभ एव। यत्र कारकविभक्तिः इति एकप्रकारः खलु। कारकद्वितीया, कारकनिमित्ते द्वितीया भवति कुत्रचित्।
केन कारकेण निमित्तेन द्वितीया भवति? कर्मकारकेन। कर्मणि द्वितीया इति अयं मुख्यविषयः। कर्मणि द्वितीया इत्युक्ते कस्यापि कर्मकारकसंज्ञा भवति चेत् तत्र द्वितीया भवति इति सुलभविषयः। प्रश्नः किम् उदेति अत्र? किं तर्हि कर्म? कर्म इति किम्? कस्य पदस्य कर्मकारकत्वं भवति इति मुख्यविषयः। तस्मिन् विषये कर्मविधायकसूत्राणि बहूनि सन्ति इति आकाङ्क्षायाम् अष्टभिः सूत्रैः कैश्चित् वार्तिकैः च कर्मसंज्ञा अभिधीयते। किं कर्म इति विधानं बहुभिः सूत्रैः भवति, अष्टभिः सूत्रैः। तस्मात् परं वार्तिकानि च सन्ति, तैः कर्मसंज्ञा अभिधीयते। किन्तु एकवारं किं कर्म इति निर्धारितं चेत् तस्य द्वितीया विभक्तिः तु केवलम् अनेन एकेन सूत्रेण एव भवति। तत् सूत्रं किं? कर्मणि द्वितीया। तर्हि आहत्य किम् अभवत्? कर्म किम् इत्यस्य निश्चयम् अन्यैः बहुभिः सूत्रैः भवति। कर्म निर्धारितम् एकवारं भवति चेत् तस्मिन् अवसरे कर्मणि द्वितीया इत्यनेन द्वितीया भवति। अयमेव विषयः। स्पष्टं वा? तर्हि अत्र सरणिः इत्युक्ते किं? प्रक्रिया और प्रोसेस। सरणिः एषा एव सरणि। सर्वासु कारकविभक्तिषु एषा एव सरणिः आदृता पाणिनिना इति स्मरणीयम्। तर्हि अस्माभिः किं स्मरणीयं? पाणिनिना आदृता इत्युक्ते फॉलोड। पाणिनिना का सरणिः आदृता? एषा एव सरणिः। का सा सरणिः? सर्वासु कारकविभक्तिषु इत्युक्ते आरम्भे कारकं किम् इति निश्चेतव्यम्। एकवारं कारकं किम् इत्यस्य ज्ञानं भवति चेत् तदनन्तरं कारकमनुसृत्य का कारकविभक्तिः भवति इति अस्माभिः निश्चितव्यं। तावदेव। उदाहरणार्थम् अत्र पश्यामः अग्रे। कः पठति इदानीम्? अन्यः कः अस्ति अत्र? स्मिता गुरुमहोदय आगतवन्तः। उत्तमं। गुरुमहोदय पठति वा? महोदय पठतु। अत्र कारकद्वितीया। कारकद्वितीया। पाचकः तण्डुलान् पचति। कर्तुरीप्सिततं कर्म। कर्तुः क्रियायाः आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। पाचकः तण्डुलान् पचति इत्यत्र पाचकः कर्ता। तस्य पाकक्रियया आप्तुम् इष्टतमः तण्डुलः कर्म। अतः कर्मभूतात् तण्डुलात् कर्मणि द्वितीयेति द्वितीया भवति। चतुर्थपृष्ठं पश्यन्तु। तर्हि कर्मणि द्वितीया इति सूत्रं द्वितीयोऽध्याये तृतीये पादे द्वितीयविभक्तिविधायकसूत्रं। किन्तु कर्मसंज्ञाविधायकसूत्रं कारकविधायकसूत्रं प्रथमोऽध्याये चतुर्थे पादे। तर्हि अत्र किं भवति? कर्तुरीप्सिततमं कर्म। तर्हि कर्तुः ईप्सिततमं कर्म। अत्र विसर्गसन्धिः, विसर्गस्य स्थाने रेफः। कर्तुः ईप्सिततमं कर्म। ईप्सिततमम् इत्युक्ते इष्टतमं यत्किमपि कर्ता बहु इच्छति तत् कर्म। उदाहरणार्थं पाचकः तण्डुलान् पचति इत्यत्र पाकक्रिया भवति। कुत्र भवति? व्यापारः पाकक्रियायाः पाचके भवति खलु। तर्हि तस्य पाकक्रियया आप्तुम् इष्टतमः तण्डुलः कर्म। विशदीकरणं कुत्र भवतु इति पाचकः इच्छन्ति? तण्डुले भवतु इति, तावदेव। तर्हि इष्टतमः तण्डुलः कर्म। अतः कर्मभूतात् तण्डुलात् एकवारं कर्म इति निर्धारितम्। अस्मिन् वाक्ये तण्डुलस्य कर्मकारकसंज्ञा अभवत्। तदनन्तरं कर्मणि द्वितीया, अनेन तस्य द्वितीया विभक्तिः अभवत्।
तण्डुलस्य तण्डुलं तण्डुलाः सन्ति चेत् तण्डुलान् इति मुख्य कर्म कारक विधायक मुख्य सूत्रम् एतत् कर्तुः ईप्सिततमं कर्म यत्किमपि कर्ता बहु इच्छति क्रियया किं भवतु इति तस्य कर्म संज्ञा एतद् उदाहरणं स्पष्टं तर्हि एतत् सूत्रं कर्म विधायक सूत्रं न तु विभक्ति विधायक सूत्रम् एतत् स्पष्टं वा एतत् सूत्रं कर्म कारक संज्ञा विधायक सूत्रं न तु विभक्ति विधायक सूत्रम् अनेन सूत्रेण कस्य कर्म कारक संज्ञा भवति इत्येव स्पष्टं भवति एकवारं कर्म संज्ञा अभवत् चेत् तस्य पदस्य द्वितीया विभक्तिः अनेन सूत्रेण कर्मणि द्वितीया इति सोपानद्वयं टू स्टेप प्रोसेस प्रथमे सोपाने कस्य कर्म संज्ञा इति निर्धारितं द्वितीये सोपाने तस्य पदस्य द्वितीया विभक्तिः निर्धारिता स्पष्टं खलु तत् कर्मपदस्य एव द्वितीया अभवत् खलु अत्र अनेन सूत्रेण किन्तु केवलं कर्मणः द्वितीया इति नास्ति अन्यानि अपि निमित्तानि सन्ति खलु यथा ग्रामं परितः वृक्षाः सन्ति तत्र कर्म नास्ति उपपदविभक्तिः तथैव वृक्षं प्रति विद्युत् प्रकाशते प्रति इत्यस्य योगेन अन्यानि निमित्तानि परन्तु तत्र कर्तुः इष्टतममपि किमपि नास्ति ग्रामं परितः वृक्षाः सन्ति तत्र सत्यं तर्हि तत्र द्वितीया विभक्तिः कारकनिमित्तेन नास्ति अस्तु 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 अत्र किम् अभवत् तण्डुलस्य कर्मकारकत्वम् अभवत् किमर्थं कर्तुः ईप्सिततमम् इति तर्हि अत्र तण्डुलान् इत्यस्य द्वितीया विभक्तिः तस्य निमित्तं किम् कारकं निमित्तं वा उपपदनिमित्तम् अत्र अथवा अन्यत् किमपि कारकमेव तण्डुलस्य कर्मकारकसंज्ञा भवति तस्मात् कारणात् तस्य द्वितीया विभक्तिः तर्हि अत्र निमित्तं कारकं निमित्तं द्वितीया विभक्तेः इत्यस्मिन् उदाहरणे तण्डुलान् इत्यस्य पदस्य द्वितीया विभक्तेः निमित्तम् अत्र कारकम् स्पष्टं तत्कारणात् तत्पदस्य तस्य पदस्य द्वितीया भवति सत्यं सत्यं तर्हि इति सोपानम् एषा एव सरणिः that's the process two step process first identify karakam and then look for that karakam what is the vibhakti that is dvitiyam sopanam कर्तुः प्रथमा विभक्ति इति सूत्रं नास्ति अस्तु अग्रे पठेम तत्र पठतु महोदय एकः प्रश्नः अस्ति तत्र पाचकः तण्डुलान् रोटिकाः पचति रोटिकाः च पचति तत्र अस्ति चेत् तत्र कर्मद्वयमस्ति सत्यं तत्रापि कारकनिमित्तेन तत्र ऐडेण्टिफै कृत्वा तस्य विभक्ति परिवर्तनं भवति वा सत्यं द्वयोः अपि कर्मसंज्ञा भवति तस्मात् कारणाद्वयोः कारकनिमित्तेन एव द्वितीया विभक्तिः भवति अत्र इष्टतमम् इत्युक्ते किम् अत्यन्तिक इष्टं किम् अस्ति इति दत्तमस्ति तस्य प्रयोजनं किम् इत्युक्ते पाचकः तण्डुलान् पात्रे पचति इति चिन्तयामः चेत् फलं कुत्र भवतु पात्रे भवतु इति पाचकस्य विवक्षा अस्ति इच्छा अस्ति किन्तु तेषु सर्वेषु कारकेषु इष्टतमं किम् अस्ति तण्डुलम् अस्ति पात्रे भवतु वा स्थाल्यां भवतु वा कुत्रापि भवतु इष्टतमं किम् अस्ति तण्डुलम् अस्ति बहूनि कारकाणि अत्र भवितुम् अर्हन्ति खलु पाचकः चमसेन पात्रे तण्डुलं पचति अत्र चमसः इति कारकं पात्रं कारकं तण्डुलं कारकं तेषु इष्टतमं कारकं किम् अस्ति तण्डुलम् अस्ति तस्मात् कारणात् तस्य कर्मसंज्ञा
इति सूक्ष्मविषयः। इष्टतमम् इति दत्तमस्ति, न केवलम् इष्टं। कर्तुः इष्टं कर्म, कर्तुः इप्सितं कर्म इत्यपि भवितुम् अर्हेत। इप्सितमम् अस्ति। इप्सितमम् अस्ति अत्र, कर्तुः प्राधान्यता इप्सितम् अस्ति। इत्येव नास्ति, इप्सिततमम्। इप्सिततमम् इत्युक्ते अत्यन्तिक इष्टं किम् अस्ति, किं सः बहु इच्छति, तस्यैव कर्मसंज्ञा। स्पष्टम्? अग्रे पठतु तर्हि। पान्तः ग्रामं गच्छन् तृणं स्पृशति, विषं भुङ्क्ते, तथा युक्तश्चानि। एकवारं तस्य अर्थः वदतु। पान्तः ग्रामं गच्छन् तृणं स्पृशति विषं भुङ्क्ते इत्युक्ते किम्? पान्तः ग्रामं गच्छन् तृणम् इत्युक्ते ग्रास्। तृणं स्पृशति, ग्रामं स्पृशति, पान्तः स्पृशति। पान्तः इत्युक्ते पथिकः, कश्चन पथिकः, यात्री। सः यात्री, उत्तमं। सः किं कुर्वन् अस्ति अत्र? ग्रामं गच्छन् अस्ति। ग्रामं गच्छन् पान्तः किं करोति? सः तृणं स्पृशति। मार्गे तृणानि सन्ति, यथा सः पद्भ्यां गच्छति तस्मिन् अवसरे किं भवति? तस्य पादस्य तृणस्य च परस्परं स्पर्शं भवति इति प्रसङ्गः। तर्हि अत्र मुख्यविषयः, पान्तः ग्रामं गच्छन् अस्ति, तस्मिन् अवसरे सः तृणं स्पृशति इति एकं वाक्यं। विषं भुङ्क्ते इति द्वितीयं वाक्यम्। अस्य पान्तस्य तत्र पथिक अस्य पथः तस्य सम्बन्धः नास्ति। अत्र कश्चन भिन्नः जनः इति चिन्तयन्तु। सः एव जनः ग्रामं गच्छन् तृणं स्पृष्ट्वा विषं भुङ्क्ते इति नास्ति, विषं भुङ्क्ते इति द्वितीयं वाक्यम्। स्पष्टं? तर्हि अत्र किं भवति? पान्थस्य अस्य पथः प्रायः प्रयोजनं, मुख्यप्रयोजनं किं? ग्रामं गच्छामि इति। ग्रामं गच्छामि इति तस्य मुख्यप्रयोजनं। तस्मिन् अवसरे तृणस्य स्पर्शमपि भवति। तृणस्य स्पर्शं भवतु इति तस्य इच्छा नास्ति। इष्टतमं कार्यं किमस्ति अत्र? ग्रामं गमनम् इति इष्टतमं तस्य प्रयोजनं। तस्मिन् अवसरे तृणस्य स्पर्शः अपि भवति इति द्वितीयं। तो कारकद्वयमस्ति तत्र, ग्राममपि प्रयोजनं मुख्यप्रयोजनम् अस्ति, ग्राममपि अस्ति गमनीयं। तृणस्य स्पर्श इति प्रयोजनमेव नास्ति, तथापि किञ्चित् कर्म भवति। तदर्थं किमर्थं तद्वितीया भवति महोदय? तृणमस्ति अत्र तस्मिन्नेव विषये अत्र सूत्रमस्ति। नथिंग इज लेफ्ट अनकवर्ड इन आवर शास्त्र बेसिकली। अत्र पठतु। तथा युक्तं च अनिप्सितं, तथा युक्तं च अनिप्सितं। पठतु। ईप्सिततमवत् क्रियया युक्तम् अनीप्सिततमपि कारकं कर्मसंज्ञं स्यात्। तावदेव। ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसंज्ञं स्यात्। तृणम् अनीप्सितम् अस्ति, ईप्सितं ग्रामं गच्छन् अस्ति, गमनम्। अत्र तम इति नास्ति, अनीप्सितम्। ईप्सिततमवत् क्रियया युक्तम् अनीप्सितम् अपि कारकं कर्मसंज्ञं स्यात्। अत्र अनीप्सितम् इत्युक्ते तृणस्पर्शम् अनीप्सितम् अस्ति। अत्र ईप्सिततमक्रिया का अस्ति? ग्रामं गमनम् इति ईप्सिततमक्रिया। तया क्रियया युक्तम् अनीप्सितं कार्यं किम् अभवत्? अत्र तृणस्य स्पर्शः। तस्यापि कारकं कर्मसंज्ञं स्यात्। तर्हि अनेन सूत्रेण तृणस्य अपि कर्मसंज्ञा भवति। एकवारं तृणस्य कर्मसंज्ञा भवति चेत् कर्मणि द्वितीया इति सूत्रेण तस्यापि द्वितीया भवति। अस्तु, स्पष्टं वा एतावत्?
आम् महोदय। पठतु अग्रे तर्हि। ईप्सिततमं कर्म भवति इति पूर्वसूत्रेण उक्तम्। अनीप्सितम् अपि कर्म भवति। तत् कथम्? तदित्थम्। भक्तः गङ्गां स्पृशति इत्यादौ यथा भक्तस्य स्पर्शनक्रियजन्यसंयोगः गङ्गायां भवति, तथैव पान्तः ग्रामं गच्छन् तृणं स्पृशति इत्यादौ अपि पान्थस्य स्पर्शनक्रियाजन्यसंयोगः तृणे भवति। किन्तु पूर्वत्र गङ्गां स्पृशामि इति भक्तस्य इच्छा अस्ति, अतो गङ्गा ईप्सिततमा तृणं स्पृशति इत्यत्र तु पान्थस्य तृणं स्पृशामि इति इच्छा नास्ति। तथापि क्रियाजन्यसंयोगरूपफलाश्रयत्वात् तृणं कर्मसंज्ञा प्राप्नोति। ईप्सिततमवत् सर्वम् अत्र भवति इच्छां विना इत्यर्थः। पान्तः ग्रामं गच्छन् तृणं स्पृशति इत्यत्र ग्रामः ईप्सिततमः एव इति। कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञां प्राप्नोति। तृणां तु उदासीनं यतः तृणस्पृशः गमनसमये नान्तरीयकतया भवति, न तु पान्थस्य इच्छया। तथापि स्पर्शजन्यसंयोगः अस्ति इति अनेन सूत्रेण तृणं कर्मसंज्ञां प्राप्नोति। ततो द्वितीया। अत्र तृणस्य उदासीनत्वेऽपि इच्छां वर्जयित्वा ईप्सिततमवत् सर्वम् अस्ति इति कर्मसंज्ञा भवति इति ज्ञेयम्। स्पष्टं वा? उदासीनत्वम् इत्युक्ते किम्? Uninterested. Uninterested, disinterested. Disinterested. Or disinterested, I don't know what's the right one, but it's unintentional. Nothing to do with it. अत्र उदाहरणद्वयमस्ति। भक्तः गङ्गां स्पृशति, अत्र ईप्सिततमा गङ्गा। अस्मिन् वाक्ये भक्तः गङ्गां स्प्रष्टुम् इच्छति, गङ्गायाः स्पर्शः भवतु इति तस्य अत्यन्तिक इच्छा अस्ति। तर्हि गङ्गा ईप्सिततमा, तर्हि कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण गङ्गायाः कर्मसंज्ञा। तदनन्तरं कर्मणि द्वितीया इत्यनेन सूत्रेण गङ्गाम् इति द्वितीयविभक्तिरूपं भवति। द्वितीय उदाहरणे पान्तः ग्रामं गच्छन् तृणं स्पृशति इत्यत्र ईप्सिततमं ग्रामं, तर्हि कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण ग्रामस्य कर्मसंज्ञा। तृणं स्पृशति इत्यत्र युक्तं च अनीप्सितम् इत्यनेन सूत्रेण तृणस्य अपि कर्मसंज्ञा। यद्यपि ईप्सिततमं नास्ति, तथापि ईप्सिततमवत् क्रियया युक्तम् अनीप्सितम् अपि कारकं कर्मसंज्ञं भवति। तदनन्तरं तृणस्य अपि द्वितीया। अयमेव विषयः। स्पष्टं वा? महोदय पठति वा अग्रे? देवदत्तः। महोदय, नान्तरिकतया भवति इत्युक्ते किम्? नान्तरीयकतया इत्युक्ते अनिच्छन्नेव। तृणस्पर्शः गमनसमये नान्तरीयकतया इत्यस्य पदच्छेदः कर्तुं शक्नुमः, किन्तु अनिच्छन्नेव भवति इत्येव चिन्तयतु इदानीं, नो चेत् विषयान्तरं भवति। अन्तरीयकतया इत्युक्ते अत्र यकारः अस्ति वा नास्ति ममापि मम आन्तरिकतया एव भवेत् अत्र, किन्तु अनिच्छन्नेव भवति, न तु पान्थस्य इच्छया। अयमेव आशयः। उदासीनत्वे। स्पष्टं वा अर्थः? एतस्य पदं किमस्ति इति द्रक्ष्यामः अनन्तरं। तर्हि अग्रे पठतु देवदत्तः। अहं पठामि वा? पठतु महोदय। स्मिता महोदय पठतु। देवदत्तः विषं भुङ्क्ते इति तु यदा वैरिणा निगृह्यमाणः अनिच्छन् अपि विषं भुङ्क्ते तदा इदम् उदाहरणम्। देवदत्तः ओदनं भुङ्क्ते इत्यत्र भुज्धातोः अर्थः गलबिलादः संयोगरूपं फलं तदनुकूलव्यापारश्च। गलबिलादः संयोगरूपफलाश्रयत्वेन इष्यमाणः ओदनः। देवदत्तः विषं भुङ्क्ते इति तु यदा वैरिणा निगृह्यमाणः अनिच्छन् अपि विषं भुङ्क्ते तदा इदम् उदाहरणम्। देवदत्तः ओदनं भुङ्क्ते इत्यत्र गलबिलादः संयोगरूपफलाश्रयत्वेन इष्यमाणः ओदनः।
अतस्तस्य कर्मसंज्ञा यथा भवति तथैव विषं भुङ्क्ते इत्यत्रापि इच्छायाः अभावे अपि गलबिलादः संयोगरूपफलाश्रयत्वात् विषस्य कर्मसंज्ञा अनेन सूत्रेण भवति। ततो द्वितीया अत्र विषस्य द्वेष्यत्वे अपि इच्छां वर्जयित्वा ईप्सिततमवत् सर्वमस्ति इति कर्मसंज्ञा भवति इति ज्ञेयम्। तर्हि अस्मिन् उदाहरणे किं यदि चिन्तयन्तु कर्तुरीप्सिततमं कर्म इत्येव सूत्रमस्ति चेत् देवदत्तः विषं भुङ्क्ते इत्यस्मिन् उदाहरणे विषं तु ईप्सिततमं नास्ति खलु, किमर्थं तस्य कर्मकारकसंज्ञा, किमर्थं तस्य द्वितीया इति प्रश्नः भवितुम् अर्हति। तस्मात् कारणात् पाणिनिना एतद् द्वितीयं सूत्रमत्र युक्तमस्ति। तथा युक्तं च अनीप्सितम् इत्युक्ते अत्र यथा देवदत्तः ओदनं भुङ्क्ते इत्यत्र भुज धातोः अर्थः कः? गलबिलादः संयोगरूपं फलम् इत्युक्ते किं? गलस्य बिलः अस्ति खलु, द होल इन् द नेक्, गलबिल अधः संयोगरूपं फलं। यदि ओदनं मुखे स्थापयित्वा तस्य चर्वणं कुर्मः तर्हि किं भवति? तस्य ओदनस्य गलबिलस्य अधः यत् भागः अस्ति, यः भागः, तेन संयोगः भवति, तद् फलम्। गलबिल अधः संयोगरूपं, गलबिलाधः संयोगरूपं फलम्। तदनुकूलव्यापारस्य, व्यापार इत्युक्ते वाट् एवर् प्रोसेस् हेस् टु हेपन् टु chew the food and then swallow, तत् सर्वं व्यापारः, तदनुकूलव्यापारः। फलं किं? गलबिलाध संयोगरूपं भुज धातोः। तर्हि प्रक्रिया तु समाना एव खलु। देवदत्तः ओदनं भुङ्क्ते अथवा देवदत्तः विषं भुङ्क्ते, द्वयोः प्रसङ्गयोः प्रक्रिया तु समाना एव, फलमपि समानमेव। किन्तु तत्र भेदः किम् इत्युक्ते देवदत्तः ओदनं भुङ्क्ते इत्यत्र कर्तुः देवदत्तस्य ओदनम् इष्टतमम् अस्ति, देवदत्तः विषं भुङ्क्ते इत्यत्र कर्तुः देवदत्तस्य विषम् इति इष्टतमम् इति न वक्तुं शक्नुमः। तथापि तथा युक्तं च अनीप्सितम् इत्यनेन सूत्रेण यतोहि अत्र प्रक्रिया समाना अस्ति, तस्मात् कारणात् विषस्य अपि कर्मकारकम् इति संज्ञा भवति। तदनन्तरं कर्मणि द्वितीया इत्यनेन द्वितीया विभक्तिः, अयमेव विषयः। तर्हि अनइंटेंशनल भवतु अनिच्छन् वा भवतु, समाना प्रक्रिया अस्ति, तेषामपि कर्मकारकत्वं भवति, अयमेव विषयः। स्पष्टम्? तर्हि मुख्यसूत्रमस्ति कर्तुरीप्सिततमं कर्म, अन्येषु प्रसङ्गेषु यत्र इच्छा नास्ति तथापि कर्मकारकसंज्ञा भवति, तत्र तथा युक्तं च अनीप्सितम् अनेन सूत्रेण। Mahoday, why it is unintentional if he is eating it? I was missing Shailaja Mahoday actually in the class. He would have asked that question, but you are asking now. Maybe stupid question, but I don't know the logic. I'm not saying stupid question. It's a good question. So I think that could get into territory, other territory, like without your desire also sometimes you eat. Well, let's forget Visham. Let's say greens. Children eat greens, vegetables. Ipsitatamam asti va? Shakani. Balakah shakani khadati. So he doesn't want to eat. Tari anipsitamam asti. Visham probably is an extreme example. It may get into a different debate. But eating vegetables, eat your greens, vayam iti vadama khalo. Something you don't like. Something you don't like. You don't like. What you eat? But does it become karma or no in that case? Yes. If we followed only this first sutram, karturipsitatam karma, then balakah shakam khadati. Atra shakam iti ipsitatam nasti. Balakah khaditum na ichchati. Tari anena sutrena karma sanya na bhavati. इति प्रश्नः उदेति। तस्मात् कारणात् द्वितीयं सूत्रमस्ति तथा युक्तं च अनीप्सितम्। अनीप्सितम् अस्ति चेदपि
क्रिया तु समाना एव अस्ति, तस्मात् कारणात् तस्यापि शाकस्यापि कर्मसंज्ञा। Nice. I think Devadattah, Visham, these were like classic examples. You will find Devadattah everywhere, not just in Vyakaranam, Shastreshu api. So these were the examples of those names. Or you can think about another case. If he was poisoned, Devadatta was poisoned. I see. So Okay. there was Visham. Yes. Devadatta Visham bhungte. Sa ishtavan va. Nice. Devadatta na ishtavan. Ah, तथापि सः भुङ्क्ते, ah. तत्रापि कर्मसंज्ञा भवति, अनिप्सितमपि। स्पष्टं? So, Mohdaya, this subject is very, very minute. It is interesting, isn't it? Yeah, very virtual and very minute. Yes. तर्हि अग्रे पठेम। शैलजा महोदया पठति वा? गोपालः गामदुग्धि। आम्। गोपालः गामदोग्धिपयः वामनः बलिं याचते वसुधां पन्तः माणवकं पन्थान् पृच्छति गुरुः बालं धर्मं ब्रूते कूशीवलः अजाः ग्रामं नयति अकथितञ्च अपादानादि विशेषैरविवक्षितं कारकं कर्मसंज्ञं स्यात् द्विकर्मकस्थले सूत्रस्यास्य प्रवृत्तिः अस्य प्रवृत्तिः यत्र भवति तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण एव सिद्धं प्रधानं कर्म अन्यत् भवत्येव तादृशकर्मणा युक्तम् अपादानं सम्प्रदानम् अधिकरणं वा भवति तत्र अपादानत्वेन अविवक्षित्वा कर्मत्वेन विवक्षायां कर्मसंज्ञा भवति अनेन सूत्रेण यस्य कर्मसंज्ञा तद्गौणं कर्म इति उच्यते। तर्हि एकवारं सामान्यतया वदामि, उदाहरणं दृष्ट्वा स्पष्टता भवति। अत्र किमस्ति इत्युक्ते अकथितञ्च, अकथितं च, अकथितञ्च मकारस्य विसर्गस्य पुनरेकवारं परसवर्णरूपं भवति अकथितञ्च। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञम्। अपादानादिविशेषैः अविवक्षितं कारकम्। द्विकर्मकस्थले सूत्रस्य अस्य प्रवृत्तिः। तर्हि अस्य सूत्रस्य प्रवृत्तिः कुत्र भवति? यत्र द्विकर्मकधातवः दृश्यन्ते तत्र, द्विकर्मकधातूनां प्रयोगः यत्र दृश्यते तत्र अस्य सूत्रस्य प्रवृत्तिः। कदा भवति? तर्हि अस्य प्रवृत्तिः यत्र भवति तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण एव सिद्धं प्रधानं कर्म अन्यद् भवति एव। यत्र कुत्रापि द्विकर्मकधातूनां प्रयोगः दृश्यते तत्र एकं कर्म प्रधानम् अन्यत् कर्म गौणम् इति वदामः। तर्हि किं कर्म प्रधानं किं गौणम् इति प्रश्ने सति कर्तुः ईप्सिततमं कर्म यदस्ति तत् प्रधानं कर्म। कर्मद्वयं खलु, द्विकर्मकधातूनां यत्र प्रयोगः अस्ति तत्र कर्मद्वयं। तयोः कर्मणोः एकं कर्म प्रधानम् अन्यत् कर्म गौणम्।
किं कर्म प्रधानम् इत्युक्ते तत्र कर्तुः ईप्सिततमं कर्म यदस्ति तत् प्रधानम्। तादृशकर्मणा युक्तम् इत्युक्ते प्रधानकर्मणा युक्तम् अपादानं सम्प्रदानम् अधिकरणं वा भवति। तत्र अपादानत्वेन अविवक्षित्वा कर्मत्वेन विवक्षायां कर्मसंज्ञां भवति। उदाहरणं द्रक्ष्यामः अत्र। पठेम अग्रे। प्रथमे उदाहरणे एव सर्वं स्पष्टं भवति। पठतु महोदय। गोपालः गां दोग्धं पयः दोग्धिपयः दुहधातोः अर्थः द्रव्यविभागरूपं फलं तदनुकूलव्यापाराश्च विभागरूपफलाश्रयात्वात् पयसः कर्तुरीप्सिततमं कर्म इत्यनेन कर्मत्वम् अतः एव अस्य मुख्यकर्मत्वं गोस्तु अविदित्वात् अपादानत्वं तदपदादानत्वस्य अविवक्षायां कर्मत्वम् अनेन विवक्ष्यते। अतः एव गोः अप्रधानकर्मत्वं ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण। गोः यदि अपादानत्वेन विवक्षा तदा गोपालः गोः पयः दोग्धि इति प्रयोगः सम्भवति। तर्हि अत्र किं जायते? गोपालः गां दोग्धी पयः इति प्रसङ्गः। अत्र किं भवति? वाक्यस्य अर्थः कः इति जानीमः वा? गोपालः कश्चन जनः, तत्र काचित् गौः, सः किं करोति? दोग्धी इत्युक्ते दोग्धी, हि मिल्क्स्। दोग्धी इति क्रियापदं। मिल्क्स्। किं? पयः दोग्धी, पयः दोग्धी। पयस् इति प्रातिपदिकं, तस्य प्रथमाविभक्ति एकवचनरूपं पयः। मनः मनस् मनः, पयस् पयः। पयः पयसि पयांसि, मनः मनसि मनांसि, वचः वचसि वचांसि। सकारान्त नपुंसकलिङ्गपदं पयः। तर्हि गोपालः किं करोति? दोग्धी। किं दोग्धी गोपालः? पयः दोग्धी। गोपालः पयः कस्मात् दोग्धी? गावात्। गौः अस्ति, तर्हि गौः। तर्हि गौः इत्यस्य अत्र द्रक्ष्यामः पञ्चमी रूपं किं भवति? गैः। अत्र अस्ति खलु, दृश्यते वा? गोशब्दः गौः प्रथमा एकवचन, तस्य पञ्चमी अस्ति गोः। गोशब्दः प्रथमा विभक्ति एकवचनं गौः, पञ्चम्यन्तं रूपं गोः। तर्हि गोपालः कस्मात् पयः दोग्धी इत्यस्य उत्तरं किम्? गोपालः गोः पयः दोग्धी इति उत्तरम्। तर्हि अत्र किं जाता? का विभक्तिः जाता? अत्र पञ्चमी विभक्तिः खलु। गोशब्दस्य गोः किमर्थम्? अपादानत्वे। गोः अपादानत्वे गोः इति रूपम् इति स्पष्टम्। यदि वक्तुः विवक्षा नास्ति, अत्र प्रधानकर्म किमस्ति? दोग्धि इति क्रियापदमस्ति। दुह धातुः, दुह धातोः अर्थः किमस्ति? द्रव्यस्य विभागः भवतु, मिल्किंग भवतु इत्यत्र प्रधानफलं किं? whatever is milked is the प्रधानफलम्। अत्र पयः इति सत्यं मुख्य प्रधानकर्म। गोः इति अपादानत्वम्, अपादानकारकं, तस्मात् गोः इति भवति। यदि वक्तुः विवक्षा नास्ति, द्विकर्मकधातुः दुह इति, दुह इति द्विकर्मकधातुः प्रधानकर्म यस्य द्रव्यस्य विभागः भवति तत् मुख्य प्रधानकर्म। अत्र अस्मिन् उदाहरणे पयः इति प्रधानकर्म, प्रधानं कर्म। गोः अपादानत्वे तस्य पञ्चमी विभक्तिः।
यदि वक्तुः विवक्षा नास्ति गोशब्दस्य मया गोः इति पञ्चम्यन्तं रूपं विवक्षितं नास्ति, विवक्षा भवितुमर्हति अस्मिन् प्रसङ्गे, तर्हि किं भवति गोशब्दस्य? अन्या कापि विभक्ति भवितुमर्हति वा? नास्ति, तथा नियमः अस्ति। वक्तुः एकं तु गोः इति रूपं ग्रहीतव्यं, ग्राह्यं, नो चेत् यदि विवक्षितं नास्ति तर्हि द्वितीयान्तम् एव भवति। अयं नियमः। स्पष्टं? तर्हि अत्र विकल्पद्वयम्। अत्र पयः द्वितीया विभक्ति वा प्रथमा? पयः इत्यस्य तु प्रधानकर्म कर्तुरीप्सितं कर्म इत्यनेन कर्मसंज्ञा, कर्मणि द्वितीया इत्यनेन द्वितीया। भवत्याः प्रश्नः अस्ति अत्र पयः इत्यस्य प्रथमा वा द्वितीया वा इति प्रश्नः सति अत्र पश्यन्तु, गोपालः पयः दोग्धि इत्येव वाक्यं चिन्तयन्तु, केवलं पदत्रयं। गां निष्कासयतु गोपालः पयः दोग्धि इति वाक्ये दोग्धि इति क्रियापदं, गोपालः कर्ता, पयः इति कर्मपदम्। तर्हि तस्य द्वितीयाविभक्तिरूपं। यतोहि पयः नपुंसकलिङ्गपदं तस्य प्रथमा विभक्ति द्वितीया विभक्तिरूपं समानम्। स्पष्टं वा? पयसः कर्तुरीप्सिततमं कर्म इत्यनेन कर्मत्वम् अत्र लिखितमस्ति खलु? इस् दट् क्लियर्? प्रधानकर्म अत्र पयः, ईप्सिततमं कर्म पयः, तस्य द्वितीया विभक्तिरूपम्। अपादानत्वे गोशब्दस्य विकल्पद्वयम्। एकं तु अपादानत्वे गोः इति भवेत्, यदि विवक्षितं नास्ति। वक्तुः विवक्षा खलु, whoever is writing, वक्तुः विवक्षा अस्ति, तस्य गोशब्दस्य पञ्चम्यन्तं रूपं मा भवतु इति सति चेत् तस्य द्वितीयान्तं रूपं भवति गाम् इति। तदेव अत्र दत्तमस्ति। एतत् द्विकर्मका धातोः स्पेशल् केस् अस्ति। सत्यं सत्यं, यथा अत्र उक्तमस्ति, अस्य प्रवृत्तिः यत्र भवति द्विकर्मकस्थले सूत्रस्य अस्य प्रवृत्तिः। अत्र स्क्रीन् मध्ये अहं दर्शयामि, पश्यन्तु। अकथितञ्च अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् द्विकर्मकस्थले सूत्रस्य अस्य प्रवृत्तिः। तर्हि बहवः धातवः न सन्ति, केवलं 12 धातवः 15 अत्र द्रक्ष्यामः के ते धातवः इति। तेषु एव स्थलेषु अस्य सूत्रस्य प्रवृत्तिः, तत्र विकल्पद्वयम्। स्पष्टं? विद्यामहोदय न श्रूयते? आम् आम् महोदय, आम् आम्, विकल्पद्वयम् अस्ति, पञ्चमी वा अपादान वा कर्मरूप। तर्हि विकल्पस्य चयनं कथं भवति? विवक्षा वक्तुः इच्छा। उत्तमं, विवक्षया, वक्तुः विवक्षया विकल्पस्य चयनं भवति। गोपालः गोः पयः दोग्धि, नो चेत् गोपालः गां पयः दोग्धि इति द्वे अपि रूपे समीचीने। स्पष्टम्? प्रश्नः कश्चन? नास्ति चेत् अत्र स्थगयामः। अत्र अन्यानि अपि उदाहरणानि सन्ति, यथा याचते, पृच्छति, ब्रूते, नयति, एते अत्र आवलिः अस्ति। द्विकर्मकधातवः एते एव। अत्र कश्चन श्लोकः अपि अस्ति, दुह्याच पच दण्डरुधि प्रच्छीचि ब्रूषास जिमत्मुषां कर्मयुक् स्याद् कथितं तथा स्यान्निहृकृष्वहाम् इति। अस्मिन् श्लोके कानि तानि के ते द्विकर्मकधातवः इत्येषाम् आवलिः अस्ति। अत्र लिखितमपि अस्ति, दोग्धि, याचते, पचति, दण्डयति इति। एतेषां यत्र प्रयोगः दृश्यते तत्र एव अस्य सूत्रस्य प्रसक्तिः। सूत्रस्य आशयः कः इत्युक्ते, एकं तु प्रधानं कर्म अस्ति, तस्य कर्तुरीप्सिततमं कर्म अनेन कर्मसंज्ञा, कर्मणि द्वितीया इत्यनेन द्वितीयाविभक्तिः। अन्यत् यत् कर्म अस्ति तस्य प्रसङ्गानुगुणं, धातोः अर्थानुगुणम् अपादानत्वं, सम्प्रदानत्वं वा अन्यत् किमपि भवितुमर्हति, अधिकरणत्वं भवितुमर्हति। तथा एव तस्य उपयोगमपि भवितुमर्हति। यदि वक्तुः इच्छा नास्ति चेत्
अपादान संप्रदान अधिकरणकारकस्य स्थाने कर्मसंज्ञा अपि अनेन सूत्रेण विवक्षितं भवति, विहितं भवति विकल्पेन। स्पष्टम्? अग्रिमायां कक्षायां पठिष्यामः। अग्रिमे सप्ताहद्वये कक्षा न भवति, यतोहि तत्र बालविहारपि नास्ति। प्रायः भवन्तः अपि सर्वे विरामं प्राप्तुम् इच्छन्ति इति चिन्तयित्वा तर्हि अस्य अध्यायस्य पठनं करोतु। बहु सूक्ष्म उत्तमः रोचकः विषयः अस्ति। मह्यं तु रोचते, भवतामपि तस्य रुचिः इदानीं जायते इति चिन्तयामि। स्थगयामः तर्हि। महोदय प्रश्न पृच्छतु। प्रश्न द्वौ स्तः महोदय। एकमस्ति समस्तपदे यदि खड्गः अनन्तरं फलकम् इति वदामः चेत् खड्गफलके वा खड्गफलकौ वा? खड्गः इति पुल्लिङ्गपदं, फलकम् इति नपुंसकलिङ्गपदं। यथा वयं मिलित्वा। अस्तु अस्तु, एकं कार्यं करोतु, मां सन्देशं प्रेषयतु, दृष्ट्वा वदामि। तत्रापि नियमाः सन्ति। आमां, तस्य समस्तपदस्य लिङ्गविषये सूत्राणि सन्ति। किम् उदाहरणमस्ति तद् दृष्ट्वा वदामि। अस्तु, अनन्तरम् अस्ति सः वने गच्छति। गम् धातुः सकर्मकः। वने गच्छति इति वक्तुं सम्यक् वा न? शक्नुमः। तस्य अर्थः भिन्नः भवति। वने गच्छति इत्युक्ते किम् अर्थः? कः अर्थः? किञ्चित् वनमस्ति, तस्मिन् वने सः इतस्ततः अटति। किञ्चित् कुत्रचित् वनमस्ति, तस्मिन् वने सः इतस्ततः अटति, वने गच्छति इति वक्तुं शक्नुमः। परन्तु सकर्मकः धातु कर्मपदम् अपेक्षितम्। सत्यं। तर्हि अत्र वने गच्छति आवश्यकमस्ति, किन्तु यथा सः गच्छति इत्यपि वक्तुं शक्नोमि। वने गच्छति इत्यपि मा चिन्तयतु, केवलम् अहं वदामि सः गच्छति इत्यपि समीचीनम्। तत्र भवेदेव इति न, गच्छति सः गतवान्, सः गच्छति। गम् धातु अकर्मकः धातु वा महोदय? न न न न, सकर्मक एव। तर्हि तत्र सर्वदा भवेतेव वाक्ये इति नास्ति। यथा सः खादति, खाद् धातुः कर्म भवितुम् अर्हति, किन्तु प्रत्येके वाक्ये कर्म दत्तमेव अस्ति इति नास्ति, इम्प्लिसिट् अस्ति बहुषु अर्थानुगुणं। यथा सः खादति इति वदामि, किं खादति इति तत्र वक्तुः विवक्षा अस्ति चेत् सः वदति, किन्तु वाक्ये सः खादति इत्येव वाक्यम् अस्ति चेत् न तत्र दोषः। I think those are simpler examples. सः वने गच्छति इत्यत्र अन्यः विषयः अस्ति, तस्य कः वा अर्थः? सः वनं गच्छति, सः वने गच्छति, अनयोः वाक्ययोः भेदः अस्ति वा न वा इति भेदः अस्ति। वने गच्छति इत्युक्ते वनम् अस्ति, वने सः इतस्ततः भेदः अस्ति, परन्तु वाक्यं सम्यक् वा न? कर्मपदम् आवश्यकं वा न? अत्र सप्तमी अस्ति। माता पचति, बालकः खादति, सः पश्यति। किं पश्यति? माता किं पश्यति, बालकः किं खादति। वाक्ये सर्वत्र आवश्यकमेव अस्ति इति नास्ति। धातुः तु सकर्मकः, अर्थानुगुणं किञ्चित् तत्र अध्यरतम् अस्ति, इम्प्लिसिट् अस्ति। वक्तुः विवक्षानुगुणम् उक्तमस्ति चेत् उत्तमं, नास्ति चेदपि उत्तमं। किन्तु अकर्मकधातुः अस्ति चेत् तत्र स्थापयितुं न शक्नुमः। सकर्मकधातूनां प्रयोगे एव एतादृशः प्रश्नः भवितुमर्हति। अस्तु, तथैव द्विकर्मकधातूनां कृते अपि सर्वत्र द्वयोः कर्मणोः उल्लेखः भवेदेव इति नास्ति। यथा पृच्छ धातुः द्विकर्मकः अस्ति इत्युक्ते द्वयोः कर्मणोः उपयोगः तत्र प्रयोजनं भवितुम् अर्हति। पथिकः बालकं मार्गं पृच्छति,
छात्रः अध्यापकं प्रश्नं पृच्छति। पृच्छति इति क्रियापदं, द्विकर्मक धातुः। अध्यापकं प्रश्नम् इति कर्मद्वयं। छात्रः अध्यापकं प्रश्नं पृच्छति। तर्हि सर्वत्र पृच्छति अस्ति चेत् कर्मद्वयस्य उपयोगं भवेदेव इति नास्ति। बालकः प्रश्नं पृच्छति, समीचीनं। बालकः अध्यापकं पृच्छति, समीचीनं। केवलं बालकः पृच्छति, तदपि समीचीनमेव। स्पष्टं? किन्तु अस्तु अकर्मकधातुः अस्ति, यथा हसति, बालकः हसति, तत्र कर्म स्थापयितुमेव न शक्नुमः किमपि, तदेव। अस्तु, स्पष्टम्? आं महोदय अस्तु, तर्हि धन्यवादः स्थगयामत्र अन्तिमां प्रार्थनां कुर्मः। अग्रिमा कक्षाद्वयम् अग्रिमं न भवति, तदनन्तरं नूतने वर्षे एव पुनर्मिलामः। सन्देशं प्रेषयामि। अस्तु, तर्हि अन्तिमां प्रार्थनां शैलजा महोदय करोति वा? ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम्। धन्यवादः। सर्वेभ्यः धन्यवादाः। पुनर्मिलामः। धन्यवादः धन्यवादः। धन्यवादः। धन्यवादः।